Pranam to my elders and greetings to my friends. If you spend 15 minutes a day, that should be enough for you to fully learn this Ashtakam by heart. If you want little kids to learn this, then it would be helpful if you sat with them for the first few days until they grasp the idea of how to do this. Let us repeat the previous day's verses before starting today's new one. ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवराचितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. Verse 4. I prostrate to the ever-auspicious Linga, the lingam that is adorned with gold and precious gems, the lingam that looks great by having Lord of Snakes coiled around it, the lingam that destroyed Daksha's Yagna. How does this challenge work? There are 8 stages to this challenge. You must complete all stages for each verse. Stage 2. Repeat each highlighted line with the slow voice. Repeat this 3 times. कनकमहामणि भूषितलिङ्गं कनकमहामणि भूषितलिङ्गं कनकमहामणि भूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं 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 दक्षसुयज्ञविनाशनलिङ्गं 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 तत्प्रणमामि सदा शिवलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम्. Stage 3. Repeat the 2 highlighted lines with the slow voice. Repeat this 3 times. कनकमहामणि भूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं कनकमहामणि भूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं
कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम्. Stage 4. Repeat the 3 highlighted lines with the slow voice. Repeat this 3 times. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयाज्ञविनाशकलिङ्गम्. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयाज्ञविनाशकलिङ्गम्. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयाज्ञविनाशकलिङ्गम्. Stage 5. Repeat the 4 highlighted lines with the slow voice. Repeat this 3 times. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयाज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयाज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयाज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. Stage 6. Sing along with the slow audio 6 times. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम्
दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं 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 दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. Stage 7. Sing along with normal speed 6 times. कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं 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 कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. Stage 8. Visit the next video to learn the next verse.